अस्मिन् संस्कृत सप्ताह महोत्सवे समेषां स्वागताभिनन्दनम्। एषा गोष्ठी संस्कृतस्य विकासः कथं स्यात्, व्याकरणशास्त्रस्य प्रसारः कथं स्यात् इति विषयम् अवलम्ब्य इयं गोष्ठी जायमाना वर्तते। वस्तुतः अस्मद् विभागाध्यक्षैः इदानीम् उक्तं यत् व्याकरणे सूत्राणि सन्ति। वस्तुतः सूत्रैः निर्मितम् एतत् शास्त्रम्। यथा तन्तुभिः सूत्रैः वस्त्राणां निर्माणं, तेनैव प्रकारेण सूत्रैः एतस्य शास्त्रस्य निर्माणं वर्तते। सूत्राणि अधिकृत्य एव अत्र व्याख्यानं वर्तते। तर्हि इयं संस्कृत भाषा व्याकरणात्मिकां शाटिकां धृत्वा लसन्ति अस्माकं हृदयेषु विराजमाना वर्तते। अतः एकेन पद्येन तावत् आरभामः। नाना सूत्र विनिर्मितां सुधवलां शब्दात्मिकां शाटिकां। नाना सूत्र विनिर्मितां सुधवलां शब्दात्मिकां शाटिकां धृत्वा अनेक सुवागपत्य सहिता। इयं संस्कृत भाषा, यथा वयं जानीमः यत् सर्वाः अपि भाषाः इमां संस्कृत भाषाम् अधिकृत्य जायमानाः वर्तन्ते। तर्हि अपत्यत्वेन सर्वाः भाषाः स्वीकृताः वर्तन्ते। नाना सूत्र विनिर्मितां सुधवलां शब्दात्मिकां शाटिकां धृत्वा नेक सुवागपत्य सहिता माधुर्य संदर्शना। इयं संस्कृत भाषा न्याय पथ प्रवृत्ता वर्तते। अतः न्यायाध्वाग्रह भास्वरा कथम इयं चलन्ति अस्मान् लक्ष्यं प्रापयति। न्यायाध्वग्रह भास्वरा यतिलयैर्मन्दं चलन्ति मुदा सैसा संस्कृत भारती शिवपदे विश्वं प्रतिष्ठापयेत्। एतादृशी इयं संस्कृत भाषा वर्तते। अत्र व्याकरणे यथा भुवः प्रभवः इत्यस्मिन् सूत्रे उदाहरणं दत्तं गंगा हिमालयात् प्रभवति। तत्र स्पष्टी अस्य प्रयोगस्य अर्थः स्पष्टीकृतः तत्र प्रकाशते इत्यर्थः। अर्थात इयं हिमाद्रेः प्रकाशिता गंगा यथा तथैव माहेश्वर सूत्रात् ये अनुबंधाः प्रकाशिताः ते मोक्ष हेतवः इति विषयम् अवलम्ब्य एकं पद्यं भक्तानां भवबन्धनं विशिथिलीकर्तुं हिमाद्रेर्यथा मोक्षे क्षुभ्य इयं प्रकाश पदवीं याता च भागीरथी। मोक्षे क्षुभ्य इयं प्रकाश पदवीं याता च भागीरथी। श्री माहेश्वर सूत्र जाल लसितात् अंत्यानुबंधात् इमे प्रत्याहार पदार्थ का समभवन जिज्ञासवे ते तथा। तर्हि अत्र अनुबंध विषयणी चर्चा वर्तते।
వస్తుతః ఎప్పుడు ఎవరికి డీల్ చేస్తున్నారు ఇది? परिभाषेन्दु शेखरे గూగుల్ మీట్ లో इनमें ये अनुबंधाः सन्ति ते अवयवाः सन्ति नवा इति विषयम् अधिकृत्य तत्र चर्चा कृता वर्तते। నేను అన్నాడు यथा जुगुप्सते इत्यत्र यः सन् प्रत्ययः वर्तते तत्र केवलं सकारः श्रूयते नकारः न श्रूयते। ఎందుకంటే ఇక్కడికి ఏం कंट्रोल లేదు। अर्थात सन् प्रत्यय घटकीभूतः यः नकारः सः सन् प्रत्ययस्य अवयवः अस्ति न वा इति तत्र प्रश्नः कृतः वर्तते। वस्तुतः इत संज्ञा कस्य भवति? इत संज्ञा योग्यता का। तर्हि इत संज्ञा योग्यता यत्र यत्र इत संज्ञा योग्यता भवति सोऽनुबन्धः प्रकीर्तितः सः अनुबन्धः। इत संज्ञकत्वम् अनुबन्धत्वम्। इत संज्ञा योग्यता यत्र सोऽनुबन्धः प्रकीर्तितः तस्मिन् अवयवत्वं वा संदेहो जायते ध्रुवम्। तस्मिन् इत संज्ञक पदार्थे अवयवत्वम् अस्ति नास्ति वा इति संदेहः जायते। वस्तुतः अवयवः कः भवति इति जिज्ञासायां यस्य वस्तुनः येन संबंधेन यत्र दर्शनं भवति यदि तस्य वस्तुनः तेनैव संबंधेन अन्यत्रापि दर्शनं स्यात् तर्हि सः अवयवः न। यथा संयोग संबंधेन वृक्षे दृष्टः काकः किंचित् क्षणानन्तरं गृहेपि संयोग संबंधेनैव दृश्यते। यथा काकः संयोग संबंधेन वृक्षे तिष्ठति तेनैव संबंधेन पुनः सः गृहेपि तिष्ठति। अर्थात उभयत्र संयोग संबंधः। वस्तुतः अवयवता कस्य भवति? अर्थात यत् वस्तु येन संबंधेन यत्र अक्षिलक्षी भवति तेनैव संबंधेन यदि अन्यत्र तस्य वस्तुनः दर्शनं न स्यात् तर्हि सः अवयवः। तर्हि अवयवत्वेन तद्गृह्यते। यथा हस्तः शरीरेण सह समवाय संबंधेन हस्तः दृश्यते एतेन संबंधेन अस्य हस्तस्य दर्शनं क्वापि न। एतस्मात् कारणात् अयं हस्तः अवयवः इति उच्यते। वस्तुतः गुप्तिचिद्भ्यः सन् इत्यनेन सूत्रेण यः सन् प्रत्ययः जुगुप्सते इत्यत्र क्रियते तत्र नकारः न श्रूयते इति विषयम् अवलम्ब्य इदानीं वच्मि। गुप्तिचिद्भ्यः अनेन यो हि विहितः सूत्रेण सन् प्रत्ययः संपूर्णो न हि दृश्यते न सहितो सोऽयं प्रयोगे क्वचित् कस्मिन्नपि प्रयोगे सन् प्रत्ययस्य नकारः न दृश्यते। तर्हि जिज्ञासा जायते एकान्ताः अथवा नवा त्रिमुनिशास्त्रे तेनुबन्धाः समे। एकान्ताः अर्थात अवयवाः। एकान्ताः अथवा नवा त्रिमुनिशास्त्रे तेनुबन्धाः समे दृश्यन्ते वयवाः सदा वयविना साकं हि निश्चक्रचम्। अवयवाः वस्तुतः अवयविना साकं दृश्यन्ते एव। वस्तुतः संबंधेन च येन यत्र भवतात् यद् वस्तुनो दर्शनम्। येन संबंधेन यस्य वस्तुनः यत्र दर्शनं भवतात् तेनान्यत्र न जायताम् अवयवः सोऽयं बुधैः कीर्तितः। यदि तेनैव संबंधेन अन्यत्र तस्य वस्तुनः दर्शनं न जायते तर्हि सः अवयवः। किन्तु उदाहरणे चिकीर्षति पदे अदृष्टो नकारः सनः। सनः नकारः
चिकीर्षति इति उदाहरणे न दृश्यते तस्मान्नो वयवः भवेदिति विचारो जायते मानसे। इदानीं अस्यां शास्त्रचर्चायां प्रातिपदिकार्थलिंग परिमाण वचन मात्रे प्रथमा इति सूत्रम् अवलम्ब्य कौमुदी विचारं प्रस्तौमि यत् प्रातिपदिकार्थलिंग परिमाण वचन मात्रे प्रथमा इति कारक प्रकरणे एतत् सूत्रं द्विपदात्मकम्। प्रातिपदिकार्थलिंग परिमाण वचन मात्रे इति सप्तम्यन्तं पदम्, प्रथमा इति प्रथमान्तं पदम्, एवञ्च द्विपदात्मकम् इदं सूत्रम्। अत्र विग्रहः तावत् पदं पदं प्रति पदं पदं प्रतिपदम् प्रतिपदम् अर्हति इति प्रातिपदिकम्। प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः, प्रातिपदिकार्थश्च लिंगञ्च परिमाणञ्च वचनञ्च इति प्रातिपदिकार्थलिंग परिमाण वचनानि। प्रातिपदिकार्थलिंग परिमाण वचनानि एव इति प्रातिपदिकार्थलिंग परिमाण वचन मात्रं तस्मिन् प्रातिपदिकार्थलिंग परिमाण वचन मात्रे इति सप्तम्यन्तं पदं, प्रथमा इति प्रथमान्तं पदम्। नमस्कार। कौमुद्यां ओझा जी का एक्सेप्ट अस्य सूत्रस्य वृत्तिः लिखिता वर्तते नियतोपस्थितिकः प्रातिपदिकार्थः। तो उनका लाल आ जा रहा है कि नाट माने वस्तुतः वो नहीं कर रहा है। एकम द्विकम त्रिकम चाथ चतुष्कम पंचकम तथा एवं पंचविध प्रातिपदिकार्थः भवन्ति। वो तो तुरंत मैसेज आ जा रहा है नाट अलाउड। अस्मिन् सूत्रे प्रातिपदिकार्थ पदेन कस्य ग्रहणम्? लिंक है वो तो सामने है। यतो हि इनको घर से स्वार्थम द्रव्यम लिंगम संख्या कारकम इति ये प्रातिपदिकार्थाः पंच प्रातिपदिकार्थाः वर्तन्ते। तत्र प्रातिपदिकार्थ मात्रे प्रथमा यह अर्थः अस्माभिः क्रियते। अतः एवं अर्थः एवं क्रियते यत् एकः नियमः अस्ति द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसंबध्यते। अत्र प्रातिपदिकार्थश्च लिङ्गञ्च परिमाणञ्च वचनञ्च इत्यत्र द्वन्द्वसमासः अस्ति। द्वन्द्वान्तं पदं वर्तते मात्र इति पदम्, अतः वृत्तौ लिखितं मात्र शब्दस्य प्रत्येकं योगः। अस्य मात्र शब्दस्य प्रत्येकं योगेन अर्थः भवति प्रातिपदिकार्थ मात्रे प्रथमा, लिंग मात्रे प्रथमा, परिमाण मात्रे प्रथमा एवं च वचन मात्रे प्रथमा। तर्हि यदि प्रातिपदिकार्थ पदेन स्वार्थ द्रव्य लिंगादीनां ग्रहणं स्यात् तर्हि अत्र लिंग पदं किमर्थं दत्तं वर्तते? सूत्रे प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इत्यस्मिन् सूत्रे प्रातिपदिकार्थ पदेन यदि स्वार्थ द्रव्य लिंगादीनां ग्रहणं तर्हि लिंगग्रहणं किमर्थम्? इदं लिंगग्रहणं बोधयति यत् प्रातिपदिकार्थ पदेन अत्र स्वार्थ द्रव्य लिंग संख्या कारकादीनां ग्रहणं न अपितु अत्र प्रातिपदिकार्थ पदं पारिभाषिकं वर्तते। अस्य अर्थः अस्ति नियतोपस्थितिकत्व रूपः, अर्थात् निश्चिता उपस्थितिर्यस्य सः नियतोपस्थितिकः। यथा राम शब्देन राम रामत्व पुंस्त एकत्वस्य नियतोपस्थितिः, एतेन अधिकार्थस्य उपस्थितिः न न्यूनार्थस्यापि उपस्थितिर्न। अतः अयं राम शब्दः नियतोपस्थितिकः। एवं स्त्रीः शब्दोऽपि स्त्री स्त्रीत्व स्त्रीत्व एकत्वस्य बोधकः। अधिकार्थोपस्थित्यभावात् न्यूनार्थोपस्थित्यभावात्
अयं प्रातिपदिकार्थः स्त्री शब्दः एवं ज्ञान शब्दमपि स्त्रीलिङ्ग नपुंसकलिङ्गे। अग्रे लिखितम् अस्ति प्रातिपदिकार्थमात्रे लिङ्गमात्राद्याधिक्ये संख्या मात्रे च प्रथमास्ति। इदानीम् एकः विचारः अस्ति यत् तटशब्दः वर्तते, तर्हि तटशब्दः पुल्लिङ्गेऽपि वर्तते, स्त्रीलिङ्गेऽपि वर्तते, क्लीबेऽपि वर्तते। तत्र यदि अस्माभिः अर्थबोधः क्रियते तर्हि तटशब्देन तट, तटस्य, तटत्वस्य, एकत्वस्य नियतोपस्थितिः। किन्तु स्त्रीप्रत्ययसंविव्याहारे तटशब्दः स्त्रीत्वबोधकः, सुप्रत्ययसंविव्याहारे पुष्पस्य बोधकः, पुल्लिङ्गस्य बोधकः, तथा च नपुंसक अम प्रत्ययेन सह क्लीबत्वस्य बोधकः। एवं रीत्या अयं तटशब्दः प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य उदाहरणं न भवितुम् अर्हति। अतएव अग्रे लिङ्गग्रहणं कृतम्। अतः मूले तत्र लिखितम् अलिङ्गाः नियतलिङ्गाश्च प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणम् अनियतलिङ्गास्तु लिङ्गमात्राद्याधिक्यस्य। अर्थात् अव्ययपदानि, अव्ययशब्दाः अलिङ्गाः, तत्र लिङ्गं न भवति। अतः नियतोपस्थितिकत्वात् ते अव्ययशब्दाः प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणं भवन्ति। तथा च ये नियतलिङ्गाः शब्दाः रामकृष्णादयः शब्दाः वर्तन्ते, ते नियतलिङ्गिनः शब्दाः सन्ति, अतः तेपि प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणं भवन्ति। किन्तु तटः गगनं पुंनपुंसकं, गगनशब्दः कदाचित् पुंस्त्वस्य बोधकः, कदाचित् नपुंसकलिङ्गस्य बोधकः। अतः गगनशब्दः अनियतलिङ्गत्वात् लिङ्गमात्राद्याधिक्यस्य उदाहरणम्। एवमेव अग्रे परिमाणमात्रे द्रोणो व्रीहिः इति प्रयोगः वर्तते। अत्रैव किञ्चित् विचारः वर्तते यत् द्रोण इत्युक्ते द्रोणत्व पुंस्त्वस्य जात्या एकत्वस्य च उपस्थितिः। एवं व्रीहिरपि उभौ अपि पदार्थौ प्रातिपदिकार्थौ, किन्तु उभयोः यः अन्वयः भवति तस्याम् अवस्थायां द्रोणो व्रीहिः इति प्रयोगः परिमाणमात्रे प्रथमा इत्यस्य उदाहरणं। कथम् इति वयम् अवलोकयामः। द्रोणो व्रीहिः इत्यस्य अर्थः अस्ति द्रोणरूपं यत् परिमाणं तत्परिच्छिन्नो व्रीहिः। अत्र अन्वयः कथं भवति? द्रोणः इत्यत्र पदद्वयं, द्रोणपदार्थः सुपदार्थश्च। तर्हि द्रोण पदार्थस्य अर्थः परिमाणविशेषः, सुपदार्थस्य द्रोण पदार्थस्य अर्थः परिमाणसामान्यं, सुपदार्थः परिमाणविशेषः। एकः नियमः अस्ति सामान्यविशेषयोः अभेदान्वयः। तर्हि अत्र अभेदान्वयात् द्रोणः इति पदं सिद्ध्यति। अयं द्रोणपदार्थस्य अन्वयः यदि व्रीहिपदार्थे क्रियते तर्हि नामार्थयोः अभेदान्वयात्, यथा नीलो घटः इत्यत्र एकः पदार्थः नीलरूपः पदार्थः, अपरः पदार्थः घट इति पदार्थः। उभयोः यदा अन्वयः भवति तदा अभेदान्वयः भवति। नामार्थयोः अभेदातिरिक्तः सम्बन्धः नास्ति इति नियमः। तर्हि नीला भिन्नो घटः इति एवं बोधः तत्र भवति। यथा तत्र भवति, यदि तथैव अत्रापि क्रियते तर्हि द्रोणा भिन्नो व्रीहि
इति रूपं भवेत्, किन्तु लोके एतादृशः प्रयोगः बाधितः वर्तते, यतोहि यः द्रोणपदार्थः अस्ति सः व्रीहिपदार्थः नास्ति, तथा च यः व्रीहिपदार्थः वर्तते सः द्रोणपदार्थः नास्ति। यथा लीटर अन्यत् पदार्थं, दुग्धं च अन्यत् पदार्थम्, उभयोः अभेदान्वयः न भवति। यथा लोके लीटर पदार्थः दुग्धवाची न, तथा च दुग्ध पदार्थः लीटरवाची न, एवमेव अत्रापि द्रोण पदार्थः व्रीहिवाची न। द्रोणेन सह व्रीहि अन्वयः न भवितुम् अर्हति। तर्हि कथम् अन्वयः स्यात्? अत्र मूले लिखितं प्रत्यार्थे परिमाणे प्रकृत्यर्थः अभेदेन संसर्गेण विशेषणम्। प्रत्यार्थे परिमाणे द्रोणः इत्यत्र यत् पदद्वयं वर्तते तत्र द्रोण इत्यस्य अर्थः परिमाणसामान्यं, सु इत्यस्य परिमाणविशेषः। अत्र प्रत्यार्थः यः परिमाणः तस्य अर्थः परिमाणविशेषः। प्रत्यार्थे परिमाणे प्रकृत्यर्थः, अत्र प्रकृतिः द्रोण इति प्रकृतिः, अयं द्रोण प्रकृतिः, इयं द्रोण प्रकृतिः। प्रत्यार्थे परिमाणे प्रकृत्यर्थः, प्रत्यार्थे परिमाणे तत्र प्रकृत्यर्थः यानी व्रीहि इति प्रकृतिः, इयं प्रकृतिः अभेदेन संसर्गेण विशेषणम्। इयं प्रकृतिः विशेषणम् अस्ति, अर्थात् द्रोण परिमाण सामान्यम् इदं विशेषणं, तथा च परिमाण विशेषः एतत् विशेष्यम्। पुनः सामान्य विशेषयोः अभेदान्वयात् द्रोण पदार्थस्य सिद्धिः। पुनः द्रोणः पदे यत् परिमाण विशेषः वर्तते अर्थात् प्रकृत्यर्थः वर्तते, सः प्रकृत्यर्थः परिच्छेद्य परिच्छेदक भावेन व्रीहौ अन्वेति। एवं रीत्या अर्थबोधो भवति यत् द्रोण रूपं यत् परिमाणं तत्परिच्छिन्नो व्रीहिः इत्यर्थः। अग्रे वचनं संख्या इति वर्तते। यथा प्रातिपदिकार्थमात्रे प्रथमा तस्य उदाहरणं रामकृष्णादयः, लिंगमात्रे प्रथमा इत्यस्य उदाहरणं तटः तटी तटं, परिमाणमात्रे प्रथमा इत्यस्य उदाहरणं द्रोणो व्रीहिः, तथा च वचनमात्रे प्रथमा इत्यस्य उदाहरणम् एकः द्वौ बहवः। अत्र मूले लिखितम् इह उक्तार्थत्वात् विभक्तेः अप्राप्तौ वचनम्। यथा एकशब्देन एकत्वस्य उपस्थितिः, सुशब्देनापि एकत्वस्य उपस्थितिः, अर्थात् एक शब्दः अपि संख्यावाची, सुशब्दः अपि संख्यावाची। यथा राम इत्युक्ते रामः रामगत एकत्वं सुपदार्थः द्योतयति। तथैव एकः इत्यत्र यः प्रकृतिः वर्तते तस्य अर्थः एकत्वं, तथा च यः प्रत्ययः वर्तते तस्यापि अर्थः एकत्वम् अस्ति। अतः प्रत्यार्थेनैव उक्तत्वात् एक शब्दे कथं प्रत्ययस्य संयोजनम्। इह उक्तार्थत्वात् यानी प्रत्यय द्वारा प्रकृतेः यः अर्थः वर्तते सः अर्थः उक्तः वर्तते। अतः विभक्तेः अप्राप्तौ एक शब्दात् विभक्ति संयोजनं न भवेत्। तर्हि एक शब्दात् विभक्तिः भवेत् एतदर्थम् एव सूत्रे वचनग्रहणम्। पुनः अयं प्रश्नः अस्ति यत् प्रयोगार्थम् एव एक शब्दात् यदि सुप्रत्ययः क्रियते तर्हि कथं न एक शब्दात् औप्रत्ययः स्यात्। अस्य उत्तरमिदं यत् अनन्वित विभक्ति कल्पनापेक्षया
अनुवादक विभक्तिर्न्याय्यम्। यथा प्रकृतिः एकत्वं ब्रवीति। यदि एक शब्दात् औ प्रत्ययः क्रियते तर्हि सः औ प्रत्ययः द्वित्वं बोधयेत्। अतः अनन्वित विभक्तिः इयम् औ विभक्तिः। अतः अस्य कल्पनापेक्षया अस्याः विभक्तेः कल्पना अपेक्षया अनन्वित विभक्ति कल्पनापेक्षया अनुवादक विभक्ति न्याय्यं भवति। अतः अनुवादक विभक्ति सुविभक्ति वर्तते। अतः एक शब्दात् सुप्रत्यय कृते सति एका एकं त्रिषु लिङ्गेषु एवं रूपं भवति इति उक्त्वा अहं विरमामि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादाः द्विवेदी